नमस्कार मित्राणि शुभसन्ध्या। तो साम्प्रतं वयं संस्कृतशिक्षणसम्बन्धीय ये खलु शब्दाः वर्तन्ते, तेषाम् आङ्ग्लरूपः किं भवति तद् वयं जानीमः एव। अत्यन्तं महत्त्वपूर्णं इत्युक्ते वीडियो भवति। अतः भवन्तः एतद् वीडियो स्वमित्रैः सह अथवा स्वसमूहेषु यदि कुत्रचित् अभ्यासं कुर्वन्ति केचन छात्राः तत् टिजिटि हैस्कूल् निमित्तं तेषां कृते भवन्तः शेर् कुर्वन्तु। येन बहवः एतेन उपकृताः भविष्यन्ति एव। ये केऽपि शब्दाः संस्कृतशिक्षणसम्बन्धीय भवन्ति तेषां सर्वेषां शब्दानां संस्कृतभाषायां किं रूपं तस्य आङ्ग्लभाषायां किं रूपं तत् जानीमः। किमर्थमित्युक्ते प्रायः परीक्षासु वयमपि पश्यामः प्रायः 3 तः 4 प्रश्नाः एतस्मात् सन्दर्भात् भवति। कदाचित् एतस्य आङ्ग्लरूपं किं भवति इति पृच्छति अथवा एतस्य आङ्ग्लपदस्य संस्कृतरूपं किम् इति पृच्छति। अतः अत्यन्तं महत्त्वपूर्णं भवति। केचन एव शब्दाः सन्ति अतः सर्वम् एकवारमेव सिंहावलोकनं कुर्मः एव। तर्हि भवन्तः अपि अस्माकं सोशियल् मीडिया सैट् मध्ये अपि अनुकरणं कर्तुम् अर्हन्ति ततः भवन्तः सूचनाः प्राप्स्यन्ति। ये केऽपि पश्यन्ति एकवारं स्वमित्रैः साकमपि एतद् लिङ्क् अपि शेर् कुर्वन्तु येन बहवः उपकृताः भविष्यन्ति एव। आरम्भं कुर्मः। प्रारम्भिके समये अस्ति यूनिट् टैटल् इति। यूनिट् टैटल् इति शब्दस्य संस्कृतरूपं भवति शीर्षकः इति। शीर्षकस्य एकम् उदाहरणं स्थापयामि। यथा अस्माकं हितोपदेशम् इति स्वीकुर्वन्ति चेत् हितोपदेशस्य कश्चन प्रथमभागः भवति एव। हितोपदेशस्य प्रथमशीर्षकं भवति। अस्माकं तत्रापि वयं जानीमः 4 अंशाः वर्तन्ते, 4 भागाः वर्तन्ते। तेषु प्रथमभागः शीर्षकः किं भवति इत्युक्ते अस्माकं मित्रलाभः इति भवति। तदेव अस्माकं किं भवति शीर्षकं भवति। अग्रे अस्ति कस्यचित् विषयस्य अपि शीर्षकं। यथा भवन्तः इदानीं मेघदूतस्य विषये रचनां लिखन्ति, प्रबन्धं लिखन्ति अथवा भारतस्य ऐतिह्यविषये प्रबन्धं लिखन्ति। तत्र शीर्षकं किं भवति भारतस्य ऐतिह्यम्। अनन्तरं तस्य सब टैटल् भवति। यथा भारतस्य ऐतिह्यमध्ये भारतस्य प्राचीन ऐतिह्यं किम् अस्ति, भारतस्य मध्यप्राचीनभारतस्य इतिहासः किम् आसीत्, आधुनिकभारतस्य इतिहासं किम् अस्ति। अतः एतत् सर्वं सब पायिण्ट् भवति। यथा संस्कृतसाहित्ये यदि पश्यामः चेत् हितोपदेशे यदि अस्माकं मुख्यं भवति अथवा मित्रलाभः इति अस्माकं शीर्षकः भवति चेत् तत्र ये कथाः सन्ति, यथा कथासु वयं वक्तुं शक्नुमः एव काककुर्मातानीं कथा, कपोतव्याधमूषिककथा, एते सर्वे उपकथाः भवन्ति। उपकथा इत्युक्ते एते सर्वे तस्य किं सब टैटल् भवन्ति। अनन्तरमस्ति उद्देश्य। उद्देश्यशब्दस्य संस्कृतरूपं किं भवति, क्षम्यताम्, ऑब्जेक्टिव्। एतस्य संस्कृतरूपं किं भवति उद्देश्य इति भवति। एतत् स्मरणे स्थापयन्तु। उद्देश्य इति शब्दस्य आङ्ग्लभाषारूपं भवति ऑब्जेक्टिव् इति। अग्रे पश्यामः सब टैटल् अथवा सब यूनिट्। एतद् विषये मया उक्तमेव। सब यूनिट् इत्युक्ते उपविभागः इति भवति। कण्टेण्ट् डिविजन् एतदपि किञ्चित् स्मरणे स्थापयन्तु। कण्टेण्ट् डिविजन् एतस्य संस्कृतरूपं किं भवति विषयविभागः अथवा विषयप्रवेशः। विषयप्रवेशः तथा किम् इत्युक्ते ग्रहणयोग्यः न भवति, तथापि मया कुत्रचित् दृष्टम् इत्यस्मात् कारणात् लिखितम्। अन्यथा कण्टेण्ट् डिविजन् इत्यस्य अस्माकम् आङ्ग्लभाषा क्षम्यतां संस्कृतरूपं किं भवति कण्टेण्ट् डिविजन् इत्युक्ते विषयविभागः इति। एतदपि स्मरणे किञ्चित् भवन्तः स्थापयन्तु एव। एकं यदि उदाहरणं वयं यदि पश्यामः कण्टेण्ट् डिविजन् इत्युक्ते कीदृशं भवति। यथा अस्माकं विषयस्य यदा प्रवेशः भवति तस्मात् पूर्वात् तस्य किं भवति इत्युक्ते तद् विभाजनं भवति। अत्र के विषयाः भवितव्यं तदेव भवति अस्माकं कण्टेण्ट् डिविजन् इति। अनन्तरम् अस्ति एक्टिविटि। एतदपि भवति गृहकार्यं, किन्तु कस्य कृते इत्युक्ते छात्रस्य कृते भवति एव। एक्टिविटि इत्युक्ते छात्रः यत्र स्वयं करोति तदेव भवति गृहकार्यम् इति। गृहे यत् कार्यं करोति तद् भवति गृहकार्यम्। अन्यथा एक्टिविटि इत्युक्ते कार्यम् इति चिन्तयन्तु। इत्युक्ते एक्टिविटि इत्युक्ते कार्यम् इति। तत्र यदि होम् एक्टिविटि इत्युक्ते गृहकार्यं, क्लास्रूम् एक्टिविटि इत्युक्ते श्रेणीकार्यम् इति भवति। अतः तव कृते इत्युक्ते आत्मनां कृते यदि कार्यम् अस्ति तद्भवति एक्टिविटि इति। परवर्ती समये स्ट्रक्चर् संरचना। संरचनाशब्दस्य आङ्ग्लरूपं किं भवति स्ट्रक्चर् इति भवति एव। तथैव परवर्ती समये अस्ति परिभाषा। कदाचित् मन्ये एतत् आप्शन् मध्ये आसीत्, अहं न स्मरामि कस्मिन् वर्षे आसीत्। यदि भवत्सु कस्यचित् यदि स्मरणे अस्ति यद् परिभाषा यदुच्यते संस्कृतभाषया क्षम्यताम् आङ्ग्लभाषया यद् परिभाषा ग्लोसरी इति उच्यते तस्य आङ्ग्लरूपं कदाचित् एवं परीक्षायां कस्मिन् वर्षे आसीत् इति भवन्तः अपि वक्तुम् अर्हन्ति। परिभाषा इत्यस्य किं भवति आङ्ग्लरूपं ग्लोसरी इति एव भवति एव। अत्र किं भवति परिभाषा इत्युक्ते शब्दस्य अर्थं वक्तव्यं भवति। यथा स्व इति शब्दस्य ओडियाभाषा किं भवति आसन्ताकाले भवति, पुनः इति शब्दस्य वारं वारम् इति भवति। ते सर्वे परिभाषा भवति। तस्य शब्दस्य अर्थम् इति वक्तुमपि शक्नुमः एव, सामान्यं भवति एव। अग्रे पश्यामः
परवर्तसमये अस्ति आत्मनिरीक्षणम्। आत्मनिरीक्षणम् इति शब्दस्य संस्कृत आङ्ग्लरूपं किं भवति? सेल्फ् चेक् एक्सैस्। सेल्फ् चेक् एक्सैस् भवति आत्मनिरीक्षणरूप शब्दस्य आङ्ग्लरूपं भवति एव। परवर्तसमये अस्ति समरी। कदाचित् प्रश्नः भविष्यति समरी इत्यस्य संस्कृतभाषायां किं रूपं भवति? समरी इत्यस्य समरी इत्यस्य किं भवति अस्माकम् आङ्ग्लभाषायां रूपं भवति सारांशः इति। एतत् सम्भवति चेत् एतस्य PDF अहं यथा सम्भवम् अहं टेलिग्राम् भवतु अथवा यत्र कुत्रापि प्रेषयितुं प्रयत्नं करोमि, तथापि एतत् सर्वं भवन्तः स्मरणे स्थापयन्तु। आन्सर् टु सेल्फ् एक्सैस् इत्युक्ते आत्मपरीक्षा उत्तरैः सह स्वयमेव परीक्षणं करोति, किन्तु कुत्र करोति न पृष्ठभागे यदि उत्तरमस्ति तद् दृष्ट्वा करोति, तदेव भवति आन्सर् टु सेल्फ् एक्सैस् इति। अग्रे गच्छामः परवर्ती। एतदपि भवन्तः स्मरन्ति चेत् यद् PGT 23 परीक्षा आसीत्, PGT मध्ये गतवर्षस्य PGT परीक्षायाम् अयं प्रश्नः आसीत् एव, देवानीतिपदः आसीत् एव। सेल्फ् एक्सिक्यूटिव् आफ् ए स्टेट्, स्टेट् एक्सिक्यूटिव् आफ् ए स्टेट्, तस्य कृते संस्कृतभाषा किं रूपं भवति? देवानीतिपदस्य प्रयोगः भवति एव। तथैव यदि इदानीं यदि पश्यामः चेत् सेल्फ् चीफ् सेक्रेटरी एव किं भवति? मुख्यसचिव इति भवति। मुख्यसचिव इत्यस्य आङ्ग्लरूपं किं भवति? चीफ् सेक्रेटरी एव। रेफरेन्स् फार् फ्यूचर् रीडिङ्ग् एतस्य किं भवति? अस्माकम् आङ्ग्लरूपं किं भवति? न अतिरिक्तपुस्तकानि, एते सहायकपुस्तकानि वदामः एव। पायिण्टर् इत्यस्य संस्कृतरूपं किं भवति? सङ्केतदण्डः, स्मरणे स्थापयन्तु। इतः पश्यन्तु इन्ट्रोडक्शन्। इन्ट्रोडक्शन् इति शब्दस्य अस्माकं संस्कृतभाषायां किं भवति? उपक्रमः इति भवति। एतत् स्मरणे स्थापयन्तु। बहुवारं परीक्षासु आगच्छति एव। भवन्तः पश्यन्ति चेत् वदन्तु इन्ट्रोडक्शन् इत्यस्य संस्कृतरूपं कस्मिन् परीक्षायाम् आसीत् इति, कस्यां परीक्षायाम् आसीत् एकवारं तदैव भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु। इन्ट्रोडक्शन् इति शब्दस्य आङ्ग्लरूपं क्षम्यतां संस्कृतरूपं भवति उपक्रमः इति। तथैव ऑब्जेक्टिव्स उद्देश्य इति भवति। लर्निंग ऑब्जेक्टिव्स इत्युक्ते शिक्षण उद्देश्यं। तथैव जनरल लर्निंग ऑब्जेक्टिव सामान्य उद्देश्यं, सामान्य शिक्षण उद्देश्यम् इति भवति। एतत् प्रश्नः अपि आसीत् मन्ये 2023 मध्ये अस्माकं हाईस्कूल टीचर एंट्रेंस टेस्ट मध्ये आसीत् एव। शिक्षण उपकरणानाम् आङ्ग्लरूपं किं भवति? तद् भवति टीचिंग एड्स इति। पूर्वज्ञानं प्रीवियस् नॉलेज, एतस्य संस्कृतरूपं किं भवति? पूर्वज्ञानम् इति भवति। पूर्वज्ञानम् अस्माकं कुत्र आगच्छति? न अस्माकम् उपस्थापनसोपाने एव, प्रारम्भिकसोपाने उपक्रमसोपाने एव एतस्य आगमनं भवति एव। उपक्रमसोपाने एतस्य इत्युक्ते आगमनं भवति एव। तदनन्तरं पश्यन्तु एतादृशः केचन, एते तु सरलः प्रश्नाः आसन्, किन्तु इतः पश्यामः चेत् केचन कष्टः शब्दाः अपि वर्तन्ते एव। अतः एतेषु विषयेषु किञ्चित् अस्माकं ध्यानेन सह द्रष्टव्यं भवति एव। यथा उच्चाङ्गस्वरः, अत्र अस्ति एकः उच्चाङ्गस्वरः। उच्चाङ्गस्वर इति शब्दस्य तद् आङ्ग्लरूपं किं भवति? कदाचित् प्रश्नः भवितुम् अर्हति एव। उच्चाङ्गस्वरः तो किम् एतस्य भवति? हाई वोल्केट्। हाई वोल्केट् इत्यस्य किं भवति? उच्चाङ्गस्वर इति शब्दस्य आङ्ग्लरूपं भवति। तथैव प्रस्तावना, कदाचित् प्रश्नः भवितुम् अर्हति एव। प्रस्तावना इति शब्दस्य किं भवति? आङ्ग्लरूपं किम् अस्ति इति कदाचित् प्रश्नः भवितुम् अर्हति एव। एतस्य PDF अपि भवन्तः प्राप्स्यन्ति, तथापि एकवारम् एतद् स्मरणे स्थापयन्तु। प्रत्येकविषयस्य अपि अर्थमपि ज्ञातव्यं भवति। प्रस्तावना अस्माकं गद्यशिक्षणे भवतु, प्रारम्भिकसमये आगच्छति प्रस्तावना। अत्र अस्ति प्रस्ताव इति शब्दस्य संस्कृत आङ्ग्लरूपं किं भवति? प्रोलेग् इति। प्रोलोग् उच्चारणं सामान्यं भवति। प्रोलोग्, प्रोलोग् इति भवति। अनन्तरम् अस्ति शिक्षकस्य कार्यं भवति, गद्यशिक्षणे आगच्छति प्रारम्भिकसमये प्रोलोग् अर्थात् प्रस्तावना, अनन्तरम् आगच्छति ऐडल् रीडिङ्ग्। ऐडल् रीडिङ्ग् इत्युक्ते आदर्शवाचनम्। ऐडल् इत्युक्ते वयं तु अवगच्छामः एव, कस्य अस्माकं सर्वेषां कश्चन ऐडल् भवति एव। तथैव ऐडल् रीडिङ्ग् इत्युक्ते आदर्शवाचनम् इति भवति। क्षम्यतां, कदाचित् अपि प्रश्नः भवितुम् अर्हति, ऐडल् रीडिङ्ग् इति शब्दस्य संस्कृतरूपं किं भवति? तद् आदर्शवाचनं भवति। प्रश्नः एवमपि भवति प्रमुखरूपेण। तथैव परवर्ती अस्ति लौड् रीडिङ्ग्। लौड् रीडिङ्ग् इत्युक्ते अनुपाठः भवति, यद् छात्रैः भवति, छात्राः यत् कुर्वन्ति तद् भवति एव अनुपाठः इति। लौड् रीडिङ्ग् भवति। प्रारम्भिकसमये आदर्शवाचनम्, अनन्तरं भवति अनुवाचनम् अथवा अनुपाठः इति भवति एव। अनन्तरम् अस्ति करेक्शन् आफ् वर्ड्, अशुद्धिसंशोधनं। यत् अस्माकं यत्र कुत्रापि इत्युक्ते किं भवति? पठनसमये अशुद्धयः भवन्ति, तेषाम् अशुद्धीनां संशोधनं भवति, तदागच्छति करेक्शन् आफ् वर्ड्। एतत् सर्वं गद्यशिक्षणस्य रूपेण, गद्यशिक्षणस्य एव यत् सोपानं तत्रैव आगच्छन्ति।
रिमूव दि डिफिकल्ट इत्युक्ते काठिन्य निवारणम् इति शब्दस्य तद् कि आङ्ग्लरूपं किं भवति रिमूव अर्थात् डिफिकल्ट अर्थात् काठिन्य अर्थात् कठिन निवारणम् अर्थात् रिमूव बाहर करिवा यत् छात्राणां सविधे यत् कष्टमस्ति तदेव निराकरणमेव अस्माकं लक्ष्यं भवति तद् भवति काठिन्य निवारणम् अनन्तरमस्ति कण्टिन्यू इति शब्दस्य आङ्ग्लरूपं भवति व्याप्तिः इति कण्टिन्यू शब्दस्य आङ्ग्लरूपं क्षम्यतां कण्टिन्यू इति आङ्ग्लशब्दस्य संस्कृतरूपं भवति व्याप्तिः इति एते सर्वे कदाचित् परीक्षासु भवितुम् अर्हन्ति एड्वर्ब् तस्य संस्कृतरूपं भवति विशेषणम् इति इतः पश्यन्तु अयं प्रश्नः अपि 2023 मध्ये आसीत् एव ट्रान्स्लेशन् इति शब्दस्य संस्कृतरूपं भवति अनुवादः इति ट्रान्स्लेशन् शब्दस्य रूपं भवति अनुवादः इति क्षणमेकं ट्रान्स्लेशन् अपि शब्दः अपि अस्माकं गतवर्षे गतसत्रे अपि आसीत् एव एतदपि स्मरणे बहूनां स्यात् एव नेक्स्ट् परवर्ती प्रश्नं पश्यामः ट्रान्स्क्रिप्शन् एतदपि स्मरणे स्थापयतु ट्रान्स्क्रिप्शन् ट्रान्स्लेशन् मध्ये बहु प्रभेदः नास्ति एव ट्रान्स्क्रिप्शन् अर्थात् अनुकृति यथा वयं संस्कृतम् इति लिखामः एतत् किं भवति ट्रान्स्लेशन् ट्रान्स्क्रिप्शन् मध्ये सामान्यं प्रभेदमेव दर्शयामि पश्यन्तु ट्रान्स्लेशन् मध्ये एतत् अस्ति संस्कृतम् इति एतस्य ओडिया ट्रान्स्लेशन् कुर्मः चेत् किं भवति संस्कृतमस्ति एतस्य ओडिया रूपम् एवं संस्कृत इति भवति अत्र तु बहुनां सन्देहः न भवति एव ट्रान्स्क्रिप्शन् मध्ये किं भवति एतदेव ओडिया भाषे अस्ति किन्तु एतद् ओडिया लिपि मध्ये लेखनीयम् इदानीं ट्रान्स्क्रिप्शन् इत्युक्ते सम्पूर्ण उत्कलसर्वकारस्य यत् संस्कृतपुस्तकमस्ति मुख्यरूपेण अष्टम नवम दशम श्रेणीपुस्तकानां ट्रान्स्क्रिप्शन् एव अस्माकम् इत्युक्ते संस्कृत मीडियं द्वारा भवति मन्ये भवन्तः यदा भवन्तु केचन यदा आगामि सत्रेषु एव संस्कृतशिक्षकरूपेण भविष्यन्ति तत्र भवन्तः तत् पुस्तकं प्राप्स्यन्ति एव ट्रान्स्क्रिप्शन् अस्ति सम्पूर्ण एव तद् अनुच्छेद यद् गद्यभागः भवति तद् ओडिया लिपि मध्ये लिखितम् अस्ति संस्कृतभाषा किन्तु ओडिया लिपि परवर्ती अस्ति एव ईम् आफ् संस्कृत लैंग्वेज तद् संस्कृतपठनस्य लक्ष्यं भवति सेण्ट्रल् अड्वैजरी बोर्ड ऑफ एजुकेशन सेण्ट्रल् अड्वैजरी बोर्ड ऑफ एजुकेशन एतदपि एतस्य अपि पश्यामः चेत् किं भवति मूलरूपेण संस्कृतरूपं यदि वयम् एतस्य यदि पश्यामः तर्हि किं भवति केन्द्रीय शिक्षा उपदेष्टा परिषत् एतत् किं भवति अस्माकं त्रिभाषासूत्र प्रणयननिमित्तं 1956 तमवर्षे एव सेण्ट्रल् अड्वैजरी बोर्ड ऑफ एजुकेशन किं करोति एव शिक्षाविभागमेव तद् किं निवेदनपत्रं प्रेषयति एव अतः एतत् स्मरणे स्थापयन् त्रिभाषासूत्रम् इत्युक्ते त्रिभाषासूत्रं सन्दर्भे कदा सूचना आगच्छति इत्युक्ते त्रिभाषासूत्रसम्पर्के सूचना आगच्छति मूलरूपेण 1956 एतत् स्मरणे स्थापनीयं भवति अच्छा परवर्ती समय अस्ति शिक्षा आयोगस्य इति शब्दस्य अस्माकं किं भवति संस्कृत आङ्ग्लरूपं किं भवति एजुकेशन कमिशन अनन्तरम् अस्ति केचन मूल अंशाः कंजेक्टिव अत्र जे इति भवति वास्तविकरूपेण सम्पूर्ण शिक्षणव्यवस्थायाः लक्ष्यत्रयं भवति तद् बेञ्जामिन् ब्लूम् महोदय उक्तवान् एव कंजेक्टिव् एम् एफेक्टिव् एम् पुनश्च तद् अस्माकं यदि किम् आङ्ग्लभाषया न चिन्तयति यदि संस्कृतभाषया चिन्तयामः ज्ञानात्मक भावात्मक मनोगत्यात्मक इति किन्तु संस्कृतशिक्षादानक्षेत्रे तद् किं भवति ज्ञानात्मक भावात्मक पुनश्च कौशलात्मक इति भवति एव तद् ज्ञानात्मक ज्ञातवन्तः कंजेक्टिव् इति एफेक्टिव् भवति भावात्मक अनन्तरं कनेक्टिव् इति कौशलात्मक भवति एव परवर्षमे अस्ति स्वशिक्षणसामग्री कदाचित् तथा एतदपि प्रश्नः अपि न आगच्छति प्रमुखरूपेण एतादृशः प्रश्नः यद्यपि न आगच्छति तथापि किञ्चित् भवन्तः एतत् स्मरणे स्थापयन्तु एकक्षणं डायरेक्टिक्स् आफ् सेल्फ् लर्निङ्ग् मेटीरियल्स् तत्र किं भवति आङ्ग्लरूपं भवति स्वशिक्षणसामग्री इति परवर्षमे अस्ति एतदपि एकवारं परीक्षायां पृष्टवान् अतः एतदपि स्मरणे स्थापयन्तु सेल्फ् एक्स्प्लानेटरी तस्य मूलरूपं किं भवति न व्याख्यानम् एक्स्प्लान् इति भवन्तः श्रुतवन्तः एक्स्प्लेन् करोति एक्स्प्लेन् अर्थात् व्याख्यानं करोति तदेव भवति किं सेल्फ् एक्स्प्लानेटरी अर्थात् स्वयं व्याख्यानम् इति भवति अनन्तरम् अस्ति सेल्फ् कण्टेण्डेड् अर्थात् स्वयं पुनः एतदपि स्मरणे स्थापयन्तु एते अपि प्रश्नाः अपि एतद् सन्दर्भात् प्रश्नाः भवन्ति एव सेल्फ् कण्टेण्डेड् अर्थात् स्वयं पूर्णः इति तस्य संस्कृतरूपं भवति परवर्ती समये अस्ति सेल्फ्
डिरेक्टेड डिरेक्ट इत्युक्ते भवन्तः अवगच्छन्ति निर्देशना इति सेल्फ डिरेक्टेड अर्थात स्वयं निर्देशक इति भवति सेल्फ मोटिविंग अर्थात स्वयं प्रेरणा आत्मप्रेरणा भवन्तः प्राप्नुवन्ति यदि अन्यस्य सफलतां भवन्तः पश्यन्ति तर्हि ईर्ष्या तु मनसि आगच्छति ईर्ष्या परम् अपि भवन्तः स्वयं आत्मप्रेरणा अपि प्राप्नुवन्ति किमपि कार्यं कर्तुमेव तद् भवति सेल्फ मोटिविंग अर्थात स्वयं प्रेरणा इति अनन्तरमस्ति सेल्फ इवाल्युएशन अर्थात स्वयं मूल्याङ्कनम् इति भवति आत्मनः मूल्याङ्कनं कुर्वन्तु प्रतिदिनं भवन्तः किं किं पठितवन्तः कियत् पठितवन्तः तस्यापि एकवारं मूल्याङ्कनं कुर्वन्तः तद् भवति स्वयं मूल्यायनम् इति सेल्फ लर्निंग अर्थात स्वयं शिक्षणं भवन्तः स्वयमपि अध्ययनं कुर्वन्तु सामान्यस्तरे एतद् किञ्चित् अहं वदामि एव स्वयं व्याख्यानं स्वयं पूर्ण स्वयं निर्देशक स्वयं प्रेरणा स्वयं मूल्याङ्कनं स्वयं शिक्षण एतेषु सन्दर्भे सामान्यरूपेण चर्चां कृत्वा अपि गच्छामः एव यथा प्रारम्भिकसमये सेल्फ लर्निंग एतस्य विषये किञ्चित् स्मरणे स्थापनीयं भवति भवन्तः स्वयं शिक्षणम् इत्युक्ते स्वयमेव अध्ययनं कदा कुर्वन्ति यदा भवन्तः पाठे रुचिः आगच्छति पाठे यदा रुचिः आगच्छति तस्मिन् समये भवन्तः किं कुर्वन्ति स्वयमेव अध्ययनस्य अधिकाधिक अध्ययनं कर्तुम् इच्छुकाः भवन्ति तथैव अत्र वदति यदा छात्रः किं करोति अथवा वयं यदा छात्रान् पाठयामः यदि वयम् उत्तमरूपेण पाठयामः अस्माकं पाठनशैली यदि सम्यक् भवति छात्रः किं भवति इतोपि तद् विषयं पठितुं स इच्छति अनन्तरं सः किं करोति इतोपि अन्यपुस्तकानि पठितुम् इच्छति तद् गृहकार्यमपि इत्युक्ते समयेन समाप्तं करोति तद् भवति एव स्वयं शिक्षणस्य अंशः एव अग्रे अस्ति स्वयं मूल्याङ्कनम् इत्युक्ते किं यद् स कियत् भवन्तः अद्य एवं कुर्वन्ति मोक् टेस्ट् यदा अस्ति टेस्ट पूर्वं भवति मोक् टेस्ट् इति मोक् टेस्ट् मध्ये किं भवति मोक् टेस्ट् भवति स्वयं इति इत्युक्ते आत्मनः मूल्याङ्कनं भवन्तः स्वयं कुर्वन्ति सेल्फ मोटिव् एतत् तु मया उक्तमेव स्पष्टरूपेण अत्र किं भवति अन्तःकरण आदिनमेव किं वयं परिश्रमं कुर्मः किमर्थं परिश्रमं कुर्मः एतावत् अहमपि शृणोमि बहवः पूर्यां स्थित्वा अपि अध्ययनं कुर्वन्ति गृहं तेषां बालेश्वरं कस्यचित् नयागडं कस्यचित् सम्बल्पुरं तथापि तादृशाः बहवः पूर्यां स्थित्वा पठनम् अध्ययनं कुर्वन्ति कारणं किम् आन्लैन् पश्यन्ति आन्लैन् पठन्ति तथा पूर्यं किमर्थं गृहं त्यक्त्वा आगत्य तिष्ठन्ति इत्युक्ते परिश्रमं कुर्वन्ति अन्यस्य सफलतां दृष्ट्वा एव चिन्तयन्ति मम अपि एवं करणीयम् आत्मना एव स्वयमेव मोटिवेटिव् भवन्ति एव स्वयं निर्देशनम् इत्युक्ते छात्रः प्रारम्भिकसमये किं करोति कस्मिंश्चित् विषयं प्रति आकृष्टः भवति परवर्तिसमये स्वयमेव अन्तः प्रेरणां सम्प्राप्य तद् कार्यम् आरम्भं करोति एव अग्रे पश्यामः अग्रे अस्ति स्पीकिंग स्किल् इत्युक्ते भाषणकौशलम् इति भवति एव स्पीकिंग स्किल् इति रीडिंग ऑफ स्केल पठनकौशल मूवमेंट इति शब्दस्य संस्कृतरूपं भवति गति स्मरणे स्थापयन्तु मूवमेंट इति शब्दस्य संस्कृतरूपं भवति गति तथैव स्मृति एतदपि किञ्चित् स्मरणे स्थापयन्तु स्मृति इति अस्ति स्मृति इति शब्दस्य अपि कदाचित् परीक्षायां प्रश्नः भविष्यति कदाचित् तु चिन्तयामः ऐषमये भविष्यति इति यथा एतद् महत्त्वपूर्णं भवति फिक्सेशन् इति भवति फिक्सेशन् स्मृति इति तथैव अग्रे अस्ति रिग्रेसिव् इति अस्ति रिग्रेसिव् अर्थात् पश्चात् गति इत्युक्ते वयम् अत्र चर्चां कृतवन्तः गति इति शब्दस्य किं भवति गति इति भवति मूवमेंट इति पश्चात् गति इत्युक्ते रिग्रेसिव् इति भवति तथैव साउंड रीडिंग एतत् स्मरणे स्थापयन्तु परीक्षायां प्रश्नः आसीत् एव साउंड रीडिंग अर्थात् मुखरतपठन अथवा सस्वरपठन अथवा मुखरतपठन इति शब्दस्य अर्थं भवति साउंड रीडिंग इति सस्वर यत्र ध्वनिः आगच्छति तदेव भवति अस्माकं किं मुख यत्र रतः भवति यत् कार्यं कर्तुं सः प्रारम्भं करोति तद् उपरि अधः यद् भवति तदेव भवति मुखरता इति मुखे यद् रतः अर्थात् सम्पूर्णं कार्यं करोति तदेव भवति मुखरता इति तद् भवति साउण्ड् ततः आगच्छति अतः तद् किं भवति अस्माकं मुखरता अथवा साउण्ड् रीडिङ्ग् इति भवति रिदम् रीडिङ्ग् एतदपि मन्ये ऐषम विकल्पेषु आसीत् एव रिदम् रीडिङ्ग् अर्थात् लययुक्तपठनं रिदम् अस्माकं कुत्र आगच्छति लय कुत्र आगच्छति न पद्यशिक्षणे एव ओरल् रीडिङ्ग् अर्थात् मौखिकपठनम् अत्र ध्वनिः एव न आगच्छति ओरल् रीडिङ्ग् इति ध्वनिः आगच्छति एतत् किञ्चित् स्मरणे स्थापनीयं ध्वनिः आगच्छति किन्तु अत्र किं भवति लिखितं भवति न भवति एव वर्ड् बै वर्ड् रीडिङ्ग् एतस्य रूपं किं भवति आक्षरिकपठनम् इति शब्दस्य आङ्ग्लरूपं किम् इति 23 मध्ये आसीत् भवन्तः स्मरणे स्थापयन्तु 23 मध्ये आसीत् एव वर्ड् बै वर्ड् रीडिङ्ग् आक्षरिकपठनं तथैव होम् रीडिङ्ग् अर्थात् गृहपठनं होम् रीडिङ्ग् इति शब्दस्य आङ्ग्लरूपं किम् अस्ति गृहपठनं सैलेण्ट् रीडिङ्ग् मौनपठनं सर्वं स्मरणे किञ्चित् स्थापयन्तु यन्त्रवत् पठनं मेकानिकल् रीडिङ्ग् यन्त्र इत्युक्ते मेकानिकल् रीडिङ्ग् इत्युक्ते यन्त्रवत् पठनं
हाँ, परवर्ती समय अस्ति सब भोकाल रीडिंग अबघोष पठन सब भोकाल अर्थात सब भोकाल रीडिंग अर्थात यद् अस्माकं घोषविद्या भवति तद् बारं बारं पठनीयं मीनिङ्ग्फुल् रीडिङ्ग् अर्थात् यत् किमपि विषयं भवन्तः पठन्ति तद् भवन्तः स्मरणे स्थापयन्ति तदेव भवति अस्माकं किं भाव मीनिङ्ग्फुल् रीडिङ्ग् अर्थं यत्र अवगमनं भवति तद् अस्माकं किं भवति सरलं पठनं भवति यदि कदाचित् भवन्तः प्रातःकाले संवादपत्रं पठन्ति तद् किं तत्र भाव अवगमनं भवति तदेव भवति मीनिङ्ग्फुल् रीडिङ्ग् अर्थात् भावग्रहणं यत्र भवति तदेव मीनिङ्ग्फुल् भवति अग्रे हा इंटेन्सिव रीडिंग अर्थात गहन पठन इंटेन्सिव रीडिंग अर्थात गहन पठनं भवति डेवलपमेंट रीडिंग विकासार्थं पठनं भवति डेवलपमेंट रीडिंग अर्थात विकासार्थक पठनं भवति रेफरेन्स रीडिंग अर्थात संदर्भ पठन यदि कश्चन विषय अस्ति अस्माकं किन्तु तद् किं भवति अस्माकं पाठ्यसम्पर्कीय नास्ति किन्तु विषयसम्बन्धीय भवति तद् भवति रेफरेन्स रीडिंग परवर्तमस्ति डिस्क्रिप्टिव रीडिंग स्क्रिप्टिव हाँ डिस्क्रिप्टिव रीडिंग अर्थात विस्तृत पठनं किं भवति डिस्क्रिप्टिव रीडिंग इति तथैव अग्रे अपि पश्यामः विशल रीडिंग विशल रीडिंग इति भवति विशल रीडिंग बसल रीडिंग अर्थात आधारित पठनम् इति भवति आधारित पठनं यदि एकवारं किञ्चित् इत्युक्ते ज्ञातव्यं भवति आधारित रीडिंग किम् इति विषये किञ्चित् चिन्तनीयं भवति यथा किं भवति अत्र विस्तृतपठनस्य एव अंशः भवति किमेव अस्माकं कस्यचित् विषयः अस्ति तद् विषयस्य सन्धि समास कारक इत्यादि विषयं सम्पूर्णरूपेण यदि पठामः तदेव भवति अस्माकं किमेव विस्तृतपठनमेव तस्यैव अंशद्वयं भवति यथा एकं भवति आधारितपठनम् अपरम् एकं भवति विमर्शात्मकपठनम् आधारितपठनम् एकम् अपरम् एकं भवति विमर्शात्मकपठनम् इति अनन्तरमस्ति विमर्शात्मकपठनम् अर्थात् रिफ्लेक्टिव् रीडिंग अर्थात् संस्कृतभाषायां किं भवति विमर्शात्मकपठनं रेट ऑफ रीडिंग पठनस्य गति फिंगर रीडिंग अर्थात शनै पठामः यथा इंग्लिश न्यूज़ पेपर अस्ति तद्भवति अस्माकं मंद रीडिंग बा मंद पठनं फिंगर रीडिंग रिमेडियल रीडिंग अर्थात सामान्य रिमेडियल अर्थात एक्स्ट्रा भवति रिमेडियल रीडिंग वयं वक्तुं शक्नुमः एक्स्ट्रा इति भवति चेत् तद्भवति अस्माकं किं सामान्य पठनं रिमेडियल रीडिंग इति यथा कश्चन विषयं यदि वयं पठनसमये यदि किं भवति अस्पष्ट भवति पुनः पठनम् अस्माकं किं सामान्य पठनं भवति यथा रिमेडियल इति ट्यूशन् यथा भवति ट्यूशन् किमर्थं गच्छन्ति भवन्तः यदा लघुशिशवः सन्ति ते ट्यूशन् गच्छन्ति तदेव भवति किं यदि कश्चन विषये यदि अस्माकं बोधगम्य न भवति विद्यालये ते ट्यूशन् प्रति गच्छामः चेत् तत्र किं भवति विषयस्य समाधानं भवति एव तदेव भवति अस्माकं रिमेडियल इत्युक्ते अतिरिक्तकक्षा तत् सामान्यपठनम् एव रिमेडियल इत्युक्ते किं यदि कश्चन विषयः अस्ति विषये अस्माकं यदि एकवारं पठनेन यदि समाधानं न भवति तद् पुनः एकवारं सामान्यरूपेण पठामः चेत् तदेव भवति रिमेडियल रीडिंग इति अग्रे अस्ति फ्री रीडिंग इत्युक्ते भवति द्रुतपठनं इंटेन्सिव रीडिंग अर्थात् गभीरपठन इतः परं भवति लेखनसम्बन्धीय भवति यथा लेखनसन्दर्भे प्रारम्भिकसमये आगच्छति ट्रान्स्क्रिप्शन् प्रश्न आसीत् एव तत् ट्रान्स्क्रिप्शन् किं भवति अस्माकम् अनुलेख इति तथैव पैराग्राफ राइटिंग प्रतिलेख इति कश्चन वीडियो मध्ये एकवारम् उक्तवान् प्रतिलेख इत्युक्ते क्षम्यतां पैराग्राफ राइटिंग इत्युक्ते रचनालेख इति किन्तु तत् स्मरणे स्थापयन पैराग्राफ राइटिंग इत्युक्ते प्रतिलेख भवति 127 पेज पश्यन्तु तदस्माकं संस्कृतशिक्षण शिक्षादान पद्धति पुस्तके डिक्टेशन श्रुतलेख श्रुते यदि लिखामः तद् भवति श्रुतलेख इति कंपोजिशन अर्थात् रचनालेख जेरक्स अर्थात् प्रतिलिपि एतत् सर्वं स्मरणे स्थापयन्तु मार्जिन अर्थात् रिक्तस्थानं तथैव ओरल एसे मौखिक प्रबन्ध यद् भाषणं भवति तद् भवति मौखिक प्रबन्ध लिखित प्रबन्ध राइटिंग एसे तद् भवति अस्माकं यद् विविध विषयेषु यदा वयं लिखामः तद् भवति अस्माकं रिटर्न एसे फ्री कन्वर्सेशन मुक्त कथनं भवति फ्री कन्वर्सेशन एतदपि लेखनस्य कश्चन अन्तर्भुक्तः भवति इत्युक्ते कथनस्य तथैव परवर्ती समये यदि पश्यामः प्रायः बहुनाम् अभवत् एव अल्प एव केचन सन्ति तदपि एकवारं समाप्तं कुर्मः एव क्यूरियस कन्वर्सेशन अर्थात कौतूहल कथनम क्यूरियस कन्वर्सेशन अर्थात कौतूहल कथनम एतदपि स्मरणे स्थापयन्तु क्यूरियस एकवारं पुनश्च स्मरणे स्थापयन्तु क्यूरियस कथनम अस्माकम् एतत् किं भवति लेखनप्रणाली मुख्यरूपेण द्विविधं भवति एकं भवति मौखिक अपरम् एकं भवति लिखित अनन्तरं तेषामपि विभाजनं विविधदृष्ट्या भवति एव अग्रे अस्ति इमोशनल कन्वर्सेशन वेगात्मक कथनं तथैव परवर्ती समय भवति किम् अस्माकं वर्णना इति
एतदपि पश्यन्तु। नरेशन् इति भवति, नरेशन् भवति वर्णना। सेण्टेन्स् एक्स्प्रेशन् अर्थात् वाक्यसम्प्रसारणम् इति भवति, सेण्टेन्स् एक्स्प्रेशन् अर्थात् वाक्यसम्प्रसारणं। डायलाग् तस्य आङ्ग्लरूपं भवति संलापः इति। स्टोरि टेलिङ्ग् अर्थात् कथाकथनं भवति, तस्य आङ्ग्लरूपं। फार्मल् ग्रामर्, एतत् प्रश्नः आसीत् फार्मल् ग्रामर् सन्दर्भे। फार्मल् ग्रामर् भवति अस्माकं तात्विकव्याकरणम् इति। तथैव क्षणमेकं, फङ्क्षनल् ग्रामर् तद्भवति व्यावहारिकव्याकरणं। व्यावहारिकव्याकरणस्यपि रूपं किं भवति इति परीक्षायां प्रश्नः आगच्छति। व्यावहारिकव्याकरणस्य अपर नाम भवति छद्मव्याकरणम् इति। तात्विकव्याकरणं फार्मल् ग्रामर्, व्यावहारिकव्याकरणं फङ्क्षनल् ग्रामर्। अनन्तरं व्याकरणपठनस्य उद्देश्यम् ऑब्जेक्टिव्स ऑफ ग्रामर, ट्रेडिशनल मेथड पारंपरिकपद्धति, टेक्स्ट बुक मेथड पाठ्यपुस्तकपद्धति, अनन्तरम् अस्ति तथैव व्याकरणशिक्षादानं विषयेषु एव एते भवन्ति एव। इंडक्टिव मेथड अर्थात भवति अस्माकम् आरोह प्रणाली, तदपि स्मरणे स्थापयन्तु। इंडक्टिव मेथड अर्थात आरोह प्रणाली, डिडक्टिव मेथड अर्थात अवरोह प्रणाली, प्रोजेक्ट मेथड अर्थात परियोजना प्रणाली, एतत् सर्वे स्मरणे स्थापयन्तु। अग्रे भवति ह्यूरिस्टिक प्रणाली, वैज्ञानिक सैद्धान्तिक प्रणाली भवति। डायरेक्ट मेथड भाषा संसर्ग प्रणाली, डायरेक्ट लैंग्वेज मेथड भवति भाषा संसर्ग प्रणाली। ट्रांसलेशन मेथड अनुवाद पद्धति। ग्रामर बेस्ड टीचिंग व्याकरण आधारित पाठ, पुनश्च प्रैक्टिस भवति अभ्यास इति। एतत् सर्वम् अस्माकं व्याकरण अनुवाद पद्धतेः 4 सोपानानि भवन्ति। ट्रांसलेशन फ्रॉम संस्कृत टू मदर टंग, संस्कृतात् मातृभाषां प्रति अनुवाद पद्धते 4 सोपानानि। एक प्रारम्भिक समय किम् अस्ति अस्माकं व्याकरण आधारित पाठ, परवर्ती समय अभ्यासः, अनन्तरं संस्कृतात् मातृभाषां प्रति, पुनश्च मातृभाषा संस्कृतभाषां प्रति, एवं प्रकारेण 4 सोपानानि सन्ति। तेषामपि आङ्ग्लरूपं वयं ज्ञातवन्तः। ग्रामर बेस्ड टीचिंग व्याकरण आधारित पाठ, अनन्तरम् अभ्यास इत्युक्ते प्रैक्टिस, अनन्तरं ट्रांसलेशन फ्रॉम टू संस्कृत टू मदर टंग। डीमेरिट्स शब्दस्य अर्थं भवति दोषाः। अनन्तरं भवति प्रत्यक्ष पद्धति सन्दर्भे प्रिपरेशन शब्दस्य किं भवति संस्कृतरूपं भवति प्रस्तुतिः इति। प्रेजेंटेशन शब्दस्य संस्कृतरूपं किं भवति उपस्थापना। कंपैरिजन शब्दस्य किं भवति संस्कृतरूपं तुलना इति। तथैव अग्रे यदि पश्यामः चेत् प्रत्येकशब्दं किञ्चित् किञ्चित् ज्ञातव्यं भवति। एते केचन महत्त्वपूर्णशब्दाः सन्ति इति अहं चिन्तयामि। आसिमिलेशन् एतस्य अपि किं भवति संस्कृतरूपं किं भवति, आसिमिलेशन् इति शब्दस्य संस्कृतरूपम् अत्र भवति आत्मीकरणम् इति। आत्मीकरणम्। एते सर्वे अस्माकं हर्वटीय पञ्चपदी यद् अस्ति तस्यैव एते अंशाः भवन्ति एव। प्रारम्भिकसमये अस्माकं प्रयोगः, पुनश्च उपस्थापना, तुलना, आत्मीकरण, अन्तरम् अस्ति किमेव प्रयोगे अर्थात् एप्लिकेशन् इति। हर्वटीय पञ्चपद्धत्याः परं किम् आगच्छति, प्रत्यक्षपद्धतिः आगच्छति। प्रत्यक्षपद्धतिमध्ये किं भवति, प्रारम्भिकसमये अस्माकं किम् आगच्छति, इंडोक्टरी स्टेज अथवा भवति उपक्रम सोपान इति। इंट्रोडक्शन यद् भवति तथैव इंट्रोक्टरी अर्थात् उपक्रम इति। परवर्ती समय अस्ति प्रेजेंटेशन स्टेज उपस्थापना सोपान, एप्लिकेशन स्टेज अर्थात् प्रयोग सोपान। तथैव प्रत्यक्षपद्धते संस्कृतरूपम् आङ्ग्लरूपं किम् अस्ति, डायरेक्ट मेथड इति। परोक्षपद्धते भवति इनडायरेक्ट मेथड इति। इंड्यूक्टिव मेथड आरोह पद्धति, डिडक्टिव मेथड अवरोह पद्धति, तथैव अन्वय पद्धति भवति प्रोज ऑर्डर मेथड भवति अस्माकम् अन्वय पद्धते किं भवति आङ्ग्लरूपं। तथैव डायरेक्ट प्रोज ऑर्डर मेथड भवति दण्डान्वय पद्धति। तथैव खण्डान्वय पद्धते किं भवति रूपं भवति इनडायरेक्ट प्रोज ऑर्डर मेथड, तद्भवति खण्डान्वय पद्धति। चिन्तयामि भवन्तः सकुशलम् एतत् सत्रम् एव भागं गृहीतवन्तः। तस्य PDF अपि भवन्तः अस्माकं टेलिग्राम्तः अथवा पुनश्च ब्लाग्तः अपि प्राप्तुम् अर्हन्ति। तावत्पर्यन्तं विरमामि। धन्यवादः। ये केपि भागं गृहीतवन्तः पुनरेकवारं वदामि, भवन्तः अपि तद् वीडियो लिङ्क् अपि मित्रैः सह शेर् कुर्वन्तु, येन बहूनाम् उपकारः भविष्यति इति। अस्तु, धन्यवादः मित्राणि।